स्मरणात्मंसां सर्वतो ये मङ्गलं लाभस्तेषां जयस्तेषां गतस्तेषां पराभवः येषामिन्देवरस्यामो हृदयस्थो जनार्दनः आपदामपहत्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र स्फैर्विजयोर्भवति ध्रुवानि धर्मधर्मम श्रुते सकल कल्याण भाजनम यत्र जायते पुरुषस्तमयं नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्तिस्तेषां ममङ्गलं येषां हृदिस्थो भगवान् मंगलायतनौ हरिः पलकिन मातृदेवो भव मातृदेवो भव पितृदेवो भव पितृदेवो भव आचार्य देवो भव आचार्य देवो भव अतिथि देवो भव अतिथि देवो भव सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो भागवतेभ्यो अस्मतु कुल आचार्येभ्यो नमो नमः सभायै सभा सरस्वत्यै नमो नमः अयं मुहूर्त शुभमुहूर्त अस्तु।